शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ शान्ति शान्ति शान्तिः। सर्वान्नानुमित्यधिकरणम् सर्वान्नानुमतिश्च प्राणात्ययेतद्दर्शनात् सर्वान्नानुमतिश्च प्राणात्ययेतद्दर्शनात् प्राणसंवादे श्रूयते छन्दोगानम् न हवा एवं विति किञ्चन अनन्नं भवति इति तथा वाजसनीनां न हवा अस्य अनन्नं जग्धं भवति नानन्नं प्रतिगृहीतम् इति सर्वमेव अस्यादनीयमेव भवतीत्यर्थः। किमितं सर्वान्नानुज्ञानं शमादिवद्विद्याङ्गं विधीयत उत स्तुत्यर्थमिति संशये विधिरिति तावत् प्राप्त। तथा हि प्रवृत्तिविशेषकर उपदेशो भवति अतः प्राणविद्यासन्निधानात् तदङ्गत्वेन इयं नियमनिवृत्तिरुपदिश्यते। नन्नु एवं सति भक्ष्याभक्ष्यविभागशास्त्रव्याघातः स्यात्? नैष दोषः, सामान्यविशेषभावात् बाधोपपत्तेः। यथा प्राणिहिंसाप्रतिषेधस्य पशुसंज्ञपनविधिना बाधः, यथा च न काञ्चन परिहरेत्तद्व्रतम् इत्यनेन वामदेव्यविद्याविषयेण सर्वस्त्रियपरिहारवचनेन तत्सामान्यविषयं गम्यागम्यविभागशास्त्रं बाध्यते। एवमनेनापि प्राणविद्याविषयेण सर्वान्नभक्षणवचनेन भक्ष्याभक्ष्यविभागशास्त्रं बाध्येत इति। एवं प्राप्ते ब्रूमः नेदं सर्वान्नानुज्ञानं विधीयत इति। न ह्यत्र विधायकः शब्दः उपलभ्यते न हवा एवं विधि किञ्चनानन्नं भवति इति वर्तमान अपदेशात्, न च असत्यामपि विधिप्रतीतौ प्रवृत्तिविशेषकरत्वलोभेनैव विधिरभ्युपगन्तुं शक्यते। अपि च स्वादिमर्यादं प्राणस्य अन्नमित्युक्त्वा इदमुच्यते नैवं पितः किञ्चिदनन्नं भवति इति। न च स्वादिमर्यादामन्नं मानुषेण देहेन उपभोक्तुं शक्यते। शक्यते तु प्राणस्य अन्नमिदं सर्वमिति विचिन्तयितुं। तस्मात् प्राणान्नविज्ञानप्रशंसार्थो अयमर्थवादो न सर्वत्रानुज्ञानविधिः तद्दर्शयति सर्वान्नानुमतिश्च प्राणात्यये इति। एतदुक्तं भवति प्राणात्यय एव हि परस्याम् आपति सर्वम् अन्नम् अदनीयत्वेन अभ्यनुज्ञायते तद्दर्शनात्। तथा हि श्रुतिश्चाक्रायणस्य ऋषे काष्ठायामवस्थायामपक्ष्यभक्षणे प्रवृत्तिं दर्शयति मटजीहतेषु कुरुषु इत्यस्मिन् ब्राह्मणे। चाक्रायणः किल ऋषेर् आपद्गतः इभ्येन सामि खादितान् कुल्माषांश्च खाद अनुपानं तु तदीयम् उच्चिष्टदोषात् प्रत्याचक्षक्षे।
कारणं चात्र उवाच न वा अजीविष्यम् इमानखादन् इति कामो म उदपानम् इति च पुनश्च उत्तरे द्युस्तानेव स्वपरोच्छिष्टान् पर्युषितान् कुल्माषान् भक्षयाम् बभूव इति तदेतद् उच्छिष्टोच्छिष्टपर्युषितभक्षणं दर्शयन्त्याः श्रुतेराशयादिशयो लक्ष्यते प्राणात्ययप्रसङ्गे प्राणसंधारणाय अभक्ष्यमपि भक्षयितव्यमिति स्वस्थावस्थायां तु तन्न कर्तव्यं विद्यावतामपीति अनुपानप्रत्याख्यानाद् गम्यते तस्मादर्थवादो न ह वा एवंपीति इत्येवमादिः अबाधाच्च अबाधाच्च एवं च सति आहारशुद्धौ सत्त्वशुद्धिरित्येवमाति भक्ष्याभक्ष्यविभागशास्त्रमबाधितं भविष्यति अपि च स्मर्यते अपि च स्मर्यते अपि च आपति सर्वान्नभक्षणमपि स्मर्यते विदुषो अविदुषश्च अविशेषेण जीवितात्ययमापन्नो यो अन्नमत्ति अतस्ततः लिप्यतेन स पापेन पद्मपत्रमिवाम्भसा इति तथा मद्यं नित्यं ब्राह्मणः सुरापस्य ब्राह्मणस्योष्णामासिं चेयुः सुरापाः क्रमयो भवन्त्यभक्ष्यभक्षणात् इति च स्मर्यते वर्जनमन्नस्य शब्दश्चातो अकामकारे शब्दश्चातो अकामकारे शब्दश्च अनन्नस्य प्रतिषेधकः कामकारनिवृत्तिप्रयोजनः काठकानां संहितायां श्रूयते तस्माद् ब्राह्मणः सुरां न पिपेत् इति सोऽपि न ह वा एवंविति इत्यस्य अर्थवादत्वात् उपपन्नतरो भवति तस्मादेवं जातीयका अर्थवादाः न विधयः इति आश्रमकर्माधिकरणं विहितत्वाच्चाश्रमकर्मापि विहितत्वाच्चाश्रमकर्मापि सर्वापेक्षाच्च इत्यत्र आश्रमकर्मणां विद्यासाधनत्वम् अवधारितम् इदानीं तु किम् अमुमुक्षोरपि आश्रममात्रनिष्ठस्य विद्याम् अकामयमानस्य तान्यनुष्ठेयानि उदाहो नैति चिन्त्यते तत्र तमेदं वेदानुवचनेन ब्राह्मणा विविदिशन्ति इत्यादिना आश्रमकर्मणां विद्यासाधनत्वेन विहितत्वात् विद्यामनिच्छतः फलान्तरं कामयमानस्य नित्यानि अननुष्ठेयानि अथ तस्यापि अनुष्ठेयानि न तर्हि येषां विद्यासाधनत्वं नित्यानित्यसंयोगविरोधादिति अस्यां प्राप्तो पठति आश्रममात्रनिष्ठस्यापि अमुमुक्षोः कर्तव्यान्येव नित्यानि कर्माणि यावज्जीवमग्निहोत्रं जुहोति इत्यादिना विहितत्वात् न हि वचनस्य अधिभारो नाम कश्चिदस्ति अथ यदुक्तं नैवं सति विद्यासाधनत्वमेषां स्यादित्यद उत्तरं पठति सहकारित्वेन च सहकारित्वेन च विद्यासहकारिणी चेतानि स्युर्विहितत्वादेव तमेदं वेदानुवचनेन ब्राह्मणा विविदिशन्ति इत्यादिना तदुक्तं सर्वापेक्षा च यज्ञादिश्रुतेरश्ववत् इति न चैतं विद्यासहकारित्ववचनम् आश्रमकर्मणां प्रयाजादिवद्विद्याफलविषयत्वं मन्तव्यम् अविधिलक्षणत्वाद् विद्यायाः असाध्यत्वाच्च विद्याफलस्य
विधिलक्षणं हि साधनं दर्शपूर्णमासाति स्वर्गफलसिषाधैषया सहकारिसाधनान्तरमपेक्ष्यते नैवं विद्या तथा च उक्तम् अत एव चाग्नीन्धनाद्यनपेक्षा इति तस्मादुत्पत्तिसाधनत्वे एव येषां सहकारित्ववाचो युक्तिः न चात्र नित्यानित्यसंयोगविरोधाशङ्क्यः कर्म अभेदेऽपि संयोगभेदात् नित्यो हि एकः संयोगो यावज्जीवादिवाक्यकल्पितो न तस्य विद्याफलत्वम् अनित्यस्त्वपरः संयोगः तमेदं वेदानुवचनेन इत्यादि वाक्यकल्पितस्तस्य विद्याफलत्वं यथा एकस्यापि खादिरत्वस्य नित्येन संयोगेन कृत्वर्थत्वम् अनित्येन संयोगेन पुरुषार्थत्वं तद्वत् सर्वथापि त एव उभयलिङ्गात् सर्वथापि त एव उभयलिङ्गात् सर्वथापि आश्रमकर्मत्वपक्षे विद्यासहकारित्वपक्षे च त एव अग्निहोत्रादयो धर्मा अनुष्ठेयाः त एव इति अवधारयन् आचार्यः किं निवर्तयति कर्मभेदशङ्कामिति ब्रूमः यथा कुण्डपायिनामयने मासमग्निहोत्रं जुह्वति इत्यत्र नित्यादग्निहोत्रात् कर्मान्तरमुपदिश्यते नैवमिह कर्मभेदोऽस्ति इत्यर्थः कुतः उभयलिङ्गात् श्रुतिलिङ्गात् स्मृतिलिङ्गाच्च श्रुतिलिङ्गं तावत् तमेदं वेदानुवचनेन ब्राह्मणा विविदिशन्ति इति सिद्धवदुत्पन्नरूपाण्येव यज्ञादीनि विविदिशायां विनियुङ्क्ते न तु जिह्वदीत्यादिवत् अपूर्वमेषां रूपमुत्पादयति इति स्मृतिलिङ्गमपि अनाश्रितकर्णफलं कार्यं कर्म करोति यः इति विज्ञातकर्तव्यदागमेव कर्म विद्योत्पत्त्यर्थं दर्शयति यस्येते अष्टाचत्वारिंशत् संस्काराः इत्याद्याच्च संस्कारत्वप्रसिद्धिर्वैदिकेषु कर्मसु तत्संस्कृतस्य विद्योत्पत्तिमभिप्रेत्य स्मृतौ भवति तस्मात् साधु इदम् अभेद अवधारणम् अनभिभवं च दर्शयति अनभिभवं च दर्शयति सहकारित्वस्यैव एतदुबोद्बलकं लिङ्गदर्शनम् अनभिभवं च दर्शयति श्रुतिर्ब्रह्मचर्यादिसाधनसम्पन्नस्य रागादिभिक्लेशैः एष ह्यात्मा न नश्यतीयं ब्रह्मचर्येणानुविन्दते इत्यादिना तस्माद् यज्ञादीन्याश्रमकर्माणि च भवन्ति विद्यासहकारीणि च इति निश्चितम् विधुराधिकरणम् अन्तरा चापि तु तद्दृष्टेः अन्तरा चापि तु तद्दृष्टेः विधुरादीनां द्रव्यादिसम्पद्रहितानां च अन्यतम आश्रमप्रतिपत्तिहीनानाम् अन्तराळवर्तिनां किं विद्यायामधिकारो अस्ति किं वा नास्ति इति संशये नास्ति इति तावत् प्राप्तम् आश्रमकर्मणां विद्याहेतुत्ववधारणात् आश्रमकर्मा असम्भवाच्च एतेषामिति एवं प्राप्ते इदमाह अन्तराच्चापि तु अनाश्रमित्वेन वर्तमानोऽपि विद्यायाम् अधिक्रियते कुतः तद्दृष्टेः रैक्ववाजक्नवीप्रभृतीनाम् एवं भूतानामभि ब्रह्मवित्तश्रुति उपलब्धेः अपि च स्मर्यते अपि च स्मर्यते संवर्तप्रभृतीनां च नग्नचर्यादियोगाद् अनपेक्षित आश्रमकर्मणामपि महायोगित्वं स्मर्यते इतिहासे ननु लिङ्गमिदं श्रुतिस्मृतिदर्शनम् उपन्यस्तं कानु खलु प्राप्तिरिति
सा अभिधीयते। विशेषानुग्रहश्च विशेषानुग्रहश्च तेषामपि च विधुरादीनाम् अविरुद्धैः पुरुषमात्रसम्बन्धिभिर्जपोपवासदेवताराधनादिभिर्धर्मविशेषैर् अनुग्रहो विद्यायाः सम्भवति। तथा च स्मृतिः जप्येनेव तु संसिद्धेद्ब्राह्मणो नात्र संशयः कुर्यादन्यत् न वा कुर्यान्मैत्रो ब्राह्मण उच्यते इति असम्भवादाश्रमकर्मणोऽपि जप्य अधिकारं दर्शयति। जन्मान्तरानुष्ठितैरपि च आश्रमकर्मभिः सम्भवत्येव विद्यायाः अनुग्रहः। तथा च स्मृतिः अनेकजन्मसंसिद्धस्ततो यादि परां गतिम् इति जन्मान्तरसञ्चितानपि संस्कारविशेषान् अनुग्रहीतॄन् विद्यायां दर्शयति। दृष्टार्थाच्च विद्या प्रतिषेध अभावमात्रेणापि अर्थिनमधिकरोति श्रवणादिषु। तस्मात् विधुरादीनामपि अधिकारो न विरुध्यते। अतस्तु इतरज्जायो लिङ्गाच्च अतस्तु इतरज्जायो लिङ्गाच्च अतस्तु अन्तराळवर्तित्वात् इतरदाश्रमवर्तित्वं जायो विद्यासाधनं श्रुतिस्मृतिसन्दृष्टत्वात् श्रुतिलिङ्गाच्च तेनैति ब्रह्मवित्पुण्यकृत्तैजसश्च इति अनाश्रमीन तिष्ठेत दिनमेकमभिद्विजः संवत्सरमनाश्रमी सिद्धित्वा कृच्छ्रमेकं चरेत् इति च स्मृतिलिङ्गात् तद्भूताधिकरणम् तद्भूतस्य तु न तद्भावो जैमिनेरपि नियमात् तद्रूपापाभेभ्यः तद्भूतस्य तु न तद्भावो जैमिनेरपि नियमात् तद्रूपाभावेभ्यः सन्धि ऊर्ध्वरेतस आश्रम इति स्थापितम्। स्थान्स्तु प्राप्तस्य कथञ्चित् ततः प्रच्युतिरस्ति नास्ति वा इति संशयः। पूर्वकर्मसु अनुष्ठानचिकीर्षया वा रागादिवशेन वा प्रच्युतोऽपि स्याद्विशेषाभावादिति। एवं प्राप्ते उच्यते तद्भूतस्य तु प्रतिपन्न ऊर्ध्वरेतोभावस्य न कथञ्चिदपि अतद्भावो न ततः प्रच्युतिः स्यात्। कुतः नियमात्तद्रूपा अभावेभ्यः। तथा हि अत्यन्तमात्मानमाचार्यकुले अवसादयन् इति अरण्यमीयादिति पदं तदो न पुनरेयादित्युपनिषत् इति आचार्येणभ्यनुज्ञातश्चतुर्नामेकाश्रमम् आविमोक्षाच्छरीरस्य सोऽनु तिष्ठेद् यथाविधि इति चैवं जातीयो नियमः प्रच्युत्यभावं दर्शयति। यथा च ब्रह्मचार्यं समाप्य गृही भवेत् ब्रह्मचर्यादेव प्रव्रजेत् इति चैवमादीन्य आरोहरूपाणि वचांस्युपलभ्यन्ते। नैवं प्रत्यवरोहरूपाणि न च एवम् आचाराः शिष्टाः विद्यन्ते। यत्तु पूर्वकर्मसु अनुष्ठानचिकीर्षया प्रत्यवरोहणमिति तदसत् श्रेयान् स्वधर्मो विगुणः परधर्मा स्वनुष्ठितात् इति स्मरणात् न्यायाच्च यो हि यं प्रतिविधीयते स तस्य धर्मो न तु यो येन स्वनुष्ठातुं शक्यते। चोदनालक्षणत्वाद्धर्मस्य न च रागादिवशात् प्रच्युतिः नियमशास्त्रस्य बलीयस्त्वात् जैमिनेरपीत्यपि शब्देन जैमिनिबादरायणयोरत्र सम्प्रतिपत्तिं शास्ति प्रतिपत्तिदार्ढ्याय। अधिकाराधिकरणं न चाधिकारिकमपि पतनानुमानात् तदयोगात्
चाधिकारिकमपि पदनानुमानात् तदयोगात्। यदि नैष्ठिको ब्रह्मचारी प्रमादाद् अवकीर्येत किं तस्य ब्रह्मचार्य अवकीर्णी नैरृतं गर्दभमालभेत इत्येतत् प्रायश्चित्तं स्यात् उदन इति न इत्युच्यते। यदपि अधिकारलक्षणे निर्णीतं प्रायश्चित्तम् अवकीर्णिवशुश्च तद्वदाधानस्य प्राप्तकालत्वात् इति तदपि न नैष्ठिकस्य भवितुमर्हति। किं कारणम्? आरूढो नैष्ठिकं धर्मं यस्तु प्रच्यवते पुनः प्रायश्चित्तं न पश्यामि येन शुद्धेः स आत्मः इति अप्रतिसमाधेयपदनस्मरणात् छिन्नशिरसैव प्रतिक्रियानुपपत्तेः उपकुर्वाणस्य तु तादृक् पदनस्मरणाभावात् उपपद्यते तत्प्रायश्चित्तम्। उपपूर्वमपि त्वेके भावमशनवत्तदुक्तम् उपपूर्वमपि त्वेके भावमशनवत्तदुक्तम् अपि त्वेक आचार्य उपपादकमेव एतदिति मन्यन्ते। यद् नैष्ठिकस्य गुरुदारादिभ्यो अन्यत्र ब्रह्मचर्यं विशीर्येत न तद् महापादकं भवति, गुरुतल्पादिषु महापादकेषु अपरिगणनात्। तस्मात् उपकुर्वाणवद् नैष्ठिकस्यापि प्रायश्चित्तस्य भावमिच्छन्ति। ब्रह्मचारित्वविशेषात् अवकीर्णत्वविशेषाच्च अशनवत्। यथा ब्रह्मचारिणो मधुमांसाशने व्रतलोपः पुनः संस्कारश्च एवमिति। ये हि प्रायश्चित्तस्य अभावमिच्छन्ति तेषां न मूलम् उपलभ्यते, ये तु भावमिच्छन्ति तेषां ब्रह्मचर्य अवकीर्णीत्येतद् अविशेषश्रवणं मूलम्। तस्मात् भावो युक्तधरः तदुक्तं प्रमाणलक्षणे समाविप्रतिपत्ति स्यात् शास्त्रस्थावातन्निमित्तत्वात् इति। प्रायश्चित्त अभावस्मरणं तु एवं सति यत्नगौरवोत्पादनार्थमिति व्याख्यातम्। एवं भिक्षुवैघानसयोरपि वानप्रस्थो दीक्षाभेदे कृच्छ्रं द्वादशरात्रं चरित्वा महाकक्षं वर्धयेत्। भिक्षुर्वानप्रस्थवत् सोमवल्लिवर्जम् स्वशास्त्रसंस्कारश्च इत्येवमादि प्रायश्चित्तस्मरणम् अनुस्मर्तव्यम्। बहिरधिकरणम् बहिस्तूभयथाभिस्मृतेराचाराच्च बहिस्तूभयथाभिस्मृतेराचाराच्च यदि ऊर्ध्वरेदसां स्वाश्रमेभ्यः प्रच्यवनं महापादकम् यदि वा उपपादकम् उभयथापि शिष्टैस्ते बहिष्कर्तव्याः। आरूढो नैष्ठिकं धर्मं यस्तु प्रच्यवते पुनः प्रायश्चित्तं न पश्यामि येन शुद्धेत् स आत्मः इति। आरूढपदिदं विप्रं मण्डलाच्च विनिःश्रितम् उद्बद्धं कृमिदष्टं च स्पृष्ट्वा चान्द्रायणं चरेत् इति चैवमादि निन्दादिशयस्मृतिभ्यः शिष्टाचाराच्च न हि यज्ञाध्ययनविवाहादीनि तैः सहाचरन्ति शिष्टाः। स्वाम्यधिकरणं स्वामिनः फलश्रुतेरित्यात्रेयः स्वामिनः फलश्रुतेरित्य त्रेयः अङ्गेषु उपासनेषु संशयः। किं तानि यजमानकर्माणि अहोस्थित ऋत्तिक्कर्माणि इति। किं तावत् प्राप्तं? यजमानकर्माणि इति। कुतः? फलश्रुतेः। फलं हि श्रूयते। वर्षदिह अस्मै वर्षयदिह वा ययेददेवं विद्वान् वृष्टौ पञ्चविधं सामोपास्ते इत्यादि। तच्च स्वामिगामी न्याय्यम्।
तस्य सांगे प्रयोगे अधिकृतत्वात् अधिकृत अधिकारत्वाच्च एवं जातीयकस्य फलं च कर्तरी उपासनानां श्रूयते वर्षत्यस्मै य उपास्ते इत्यादि। ननु ऋत्तिजोऽपि फलं दृष्टम् आत्मनेवायजमानाय वा यं कामं कामयते तमागायति इति न तस्य वाचनिकत्वात् तस्मात् स्वामिन एव फलवत्सूपासनेषु कर्तृत्वमित्यात्रेय आचार्यो मन्यते। आर्तिज्यमित्यौडुलोमिस्तस्मै हि परिक्रियते आर्तिर्ज्यमित्यौडुलोमिस्तस्मै हि परिक्रियते नेतदस्ति स्वामिकर्माणि उपासनानीति ऋत्विक्कर्माणि एतानि स्यूरिति औडुलोमिराचार्यो मन्यते। किं कारणं तस्मै साङ्गाय कर्मणे यजमानेन ऋत्विक् परिक्रियते तत्प्रयोगान्तःपादीनि च उद्गीथादि उपासनानि अधिकृत अधिकारित्वात् तस्मात् गोदोहनादिनियमवत् एव ऋत्तिग्भिर्निर्वर्त्येरन् तथा च तं हब्बगोदाल्भ्यो विदां चकार सहत्नैमिषीयाणाम् उद्गादाबभूव इत्यु उद्गात्र कर्तृकतां विज्ञानस्य दर्शयति। यत्तूक्तं कर्त्राश्रयं फलं श्रूयत इति नैष दोषः परार्थत्वादृत्तिजो अन्यत्र वचनात् फलसम्बन्धानुपपत्तेः श्रुतेश्च श्रुतेश्च यां वै काञ्चनयज्ञऋत्विज आशिषमाशासते इति यजमानायेव तामाशासत इति होवाच इति तस्मादुह्येवं विदुद्गादा ब्रूयात् कं ते काममागायानीति इति तच्च ऋत्विक्कर्तृकस्य विज्ञानस्य यजमानगामीफलं दर्शयति तस्मादङ्गोपासनानां ऋत्तिक्कर्मत्वसिद्धिः। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ शान्ति शान्ति।